उद्गच्छ तत्सवकरादमृतं हरत्सु दैत्येषु तान् शरणाननुनीय देवान् सद्यस्तिरोदधितदेव भवत्प्रभावात् उद्यत्स्वयुध्य कलहादितिजा बभूवुः श्यामां रुचापि वयसापि तनुं तदानीं प्राप्तोऽसि तुङ्गकुचमण्डलभङ्गुरां त्वं पीयूषकुम्भकलहं परिमुच्य सर्वे तृष्णाकुलाः प्रतिययुस्त्वदुरोजकुम्भे का त्वं मृगाक्षि विभजस्व सुधामिमामि त्यारूढरागविवशानभियाच्यतोमून् विश्वस्य ते मयि कथं कुलटास्मि दैत्या इत्यालपन्नपि सुविश्वसितानतानीः मोदात्सुधाकलशमेषु ददत्सु सान्त्वं दुश्चेष्टितं मम सहत्वमिति ब्रुवाणा पङ्क्तिप्रभेदविनिवेशितदेवदैत्या लीलाविलासगदिभिः समदासुधां ताम् अस्मास्वियं प्रणयिनीत्यसुरेषु तेषु जोषं स्थितेष्वत समाप्य सुधां सुरेषु त्वं भक्तलोकवशगो निजरूपमेत्य स्वर्भानुमर्धपरिपीतसुधं व्यलावी त्वत्तः सुधाहरणयोग्यफलं परेषु दत्त्वा गते त्वयि सुरैः खलु ते व्यगृह्णन् घोरेधमूर्च्छतिरणे बलिदैत्यमाया व्यामोहिते सुरगणे त्वमिहाविरासीः त्वं कालनेमिमधमालिमुखाञ्जगन्त शक्रो जघानबलिजम्भवलान् सपाकान् शुष्कार्द्रदुष्करवधेन मुचौचलूने फेनेन नारदगिरा न्यरुणो रणं तम् योषावपुर्दनुजमोहनमाहितं ते श्रुत्वा विलोकनकुतूहलवान् महेशः भूतैः समं गिरिजया जगतः पदं ते स्तुत्वा ब्रवीदभिमदं त्वमधोतिरोधाः आरामसीमनि च कन्दुकघातलीला लोलायमाननयनां कमनीं मनोज्ञां त्वामेक्षवीक्ष्य विगलद्वसनां मनोभू वेगादनङ्गरिपुरङ्ग समालिलिङ्ग भूयोऽपि विद्रुतवतीमुपधाव्य देवो वीर्यप्रमोक्षविकसत्परमार्थबोधः त्वन्मानितस्तव महत्त्वमुवाच देव्यै तत्तादृशस्त्वमव वातनिकेतनाथा